दैत्रीय ब्राह्मणे द्वितीयाष्टहे अष्टम प्रभाटः अश्वमेध ब्राह्मणं वैश्वदेवं काण्डं तत्र प्रदममहः हरिः ओं सांग्रहण्येष्ट्यायजते इमां जनताकुं संगृह्णानीति द्वादशारद्निरसना भवति द्वादशमासा संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदस्वमेधसमृद्ध्यै पुण्यनामदेव यजनमत्यवस्यति पुण्यामेव तेन कीर्तिमभिजयति अवतादीन्द्रेद्विजसमावहत्य सुब्रह्मण्यायाः सुवर्गश्च लोकश्च समस्यै केशश्मश्रुवपते नगानि निकृन्तते तथोधावते स्नादी अहतं वाच परिधत्ते पाप्मनो बहत्यै वाचं यद्वोपवसति सुवर्गश्च लोकश्च गुप्त्यै रात्रिं जगरायन्त आसते सुवर्गश्च लोकश्च समस्यै तदुष्टय आपो भवन्ति सदसपो वा अश्वप्राजापत्य समृद्ध्यै तादिक्य समामृदा भवन्ति दिक्षु वा आपः अन्नं वा आपः अब्जो वा अन्नं जायते यदेवाप्योन्नं जायते तदवरुन्धे तासु ब्रह्मो तनं वचति प्रेत एव ददाति सदोसराभो भवति दिक्स्वेव प्रतिष्ठति उपयदो रुग्मौ भवतः उपयद एवास्मिन् रचं ददाति उत्तरदे सुदत्वाय सर्विस्वान् भवति मेत्यत्वाय चत्वार आरुषेया प्राश्नन्ति दिशामेव ज्योतिषि जुहोति चत्वारि हिरण्यानि ददाति दिशामेव ज्योतिगुं च वरुन्धे यदाज्यमुत्सृज्यते तस्मिन् रसनां युनक्ति प्रजापतिर्वावो धनः रेताज्यं यदाज्ये रसनां युनक्ति प्रजापतिमेव रेचते दशा समर्दयति दर्भमयी रसना भवति बहुवा येष कुचरो मेत्यमुपगच्छति यदस्वः पवित्रं वै दर्भाः यद्दर्भमयी रसना भवति पुनाद्येवैनं भूतमेनं मेत्यमालपदे अश्वश्च वा आलब्धस्य महिमोदग्रामथ स महद्विज प्राविशते तन्महद्विजामहद्विक्त्वं यन्महद्विज प्राश्नन्ति महिमानमेवास्मिन् ददाति अश्वश्च वा आलब्धश्च रेदबुदग्रामत् तत्सुवर्णगुं हिरण्यं भवते यत्सुवर्णगुं हिरण्यं ददाति रेत एव तद्ददाति ओदने ददाति रेतो वा वोधनः रेतो हिरण्यं रेतसैवास्मिन् रेतो ददाति यो वै ब्रह्मणे देवेभ्य प्रजापतये प्रतिप्रोज्यास्वमेत्यं बध्नाति आदेवदा आप्यो वृच्छते पापीयान् भवति य प्रतिप्रोच्य न देवदा आप्यावृच्छते वसीयान् भवति यदा
ब्रह्मन्